भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य नवदशः पाठः। नवदशः अकारान्तः पुल्लिङ्गः नवदश शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। नवदशः विशेषणं पाठः विशेष्यः। नव च दश च नवदश नवदशानां पूर्णः नवदशः। 19वां पाठ दीर्घसूत्री विनश्यति। दीर्घसूत्री नकारान्तः पुल्लिङ्गः दीर्घसूत्रिन् शब्दः प्रथमा विभक्तिः एकवचनं। विनश्यति णश अदर्शने धातुः विपूर्वक णश अदर्शने धातुः लट्लकार प्रथमपुरुषः एकवचनं। धीरे कार्य करने वाला नष्ट होता है। अथ कश्चिन् मार्जारो मोषकान् अनुधावन् प्राप्तः किमपि क्षेत्रम्। अथ अव्ययः कश्चित् अव्ययः मार्जारः अकारान्तः पुल्लिङ्गः मार्जारशब्दः प्रथमा विभक्तिः एकवचनं। मूषकान् अकारान्तः पुल्लिङ्गः मूषकशब्दः द्वितीया विभक्तिः बहुवचनं। अनुधावन् तकारान्तः पुल्लिङ्गः अनुधावत् शब्दः प्रथमा विभक्तिः एकवचनं। प्राप्तः अकारान्तः पुल्लिङ्गः प्राप्तशब्दः प्रथमा विभक्तिः एकवचनं। किं सर्वनाम नपुंसकलिङ्ग किं शब्दः द्वितीया विभक्तिः एकवचनम्। अपि अव्ययः क्षेत्रम् अकारान्तः नपुंसकलिङ्ग क्षेत्रशब्दः द्वितीया विभक्तिः एकवचनम्। कश्चित् विशेषणं मार्जारः विशेष्यः। किं विशेषणं क्षेत्रं विशेष्यः। कोई बिल्ली चूहों के पीछे दौड़ता हुआ किसी स्थान को प्राप्त हुआ। तत्र यावदाखुमेकं धृत्वा तिष्ठत्यसौ घ्रसनपरः तावत् सस्यं भक्षयितुं तदेव स्थानमुपागतः कोऽपि जम्बूकः। तत्र अव्ययः यावत् अव्ययः आखुम् उकारान्तः पुल्लिङ्गः आखुशब्दः द्वितीया विभक्तिः एकवचनं। एकं सर्वनाम पुल्लिङ्ग एकशब्दः द्वितीया विभक्तिः एकवचनं। धृत्वा अव्ययः तिष्ठति स्थागतिनिवृत्तौ धातुः लट्लकार प्रथमपुरुषः एकवचनं। असौ सर्वनाम पुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं। ग्रसनपरः अकारान्तः पुल्लिङ्गः ग्रसनपरशब्दः प्रथमा विभक्तिः एकवचनं। तावत् अव्ययः सस्यम् अकारान्तः नपुंसकलिङ्ग सस्यशब्दः द्वितीया विभक्तिः एकवचनं। भक्षयितुम् अव्ययः तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनम्। एव अव्ययः स्थानम् अकारान्तः नपुंसकलिङ्ग स्थानशब्दः द्वितीया विभक्तिः एकवचनम्। उपागतः अकारान्तः पुल्लिङ्गः उपागतशब्दः प्रथमा विभक्तिः एकवचनं। कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः जम्बूकः अकारान्तः पुल्लिङ्गः जम्बूकशब्दः प्रथमा विभक्तिः एकवचनम्। एकं विशेषणम् आखुं विशेष्यः। असौ विशेषणं ग्रसनपरः विशेष्यः। तत् विशेषणं स्थानं विशेष्यः। कः विशेषणं जम्बूकः विशेष्यः। वह वहाँ जितने में एक चूहे को पकड़कर खाता हुआ ठहरता है उतने में एक सियार अनाज खाने के लिए उसी स्थान को प्राप्त हुआ। ततः आत्मनः क्षुधां प्रशाम्य तौ परस्परम् अवदताम्। ततः अव्ययः आत्मनः नकारान्तः पुल्लिङ्गः आत्मन् शब्दः षष्ठी विभक्तिः एकवचनं। क्षुधाम् आकारान्तः स्त्रीलिङ्गः क्षुधा शब्दः द्वितीया विभक्तिः एकवचनं। प्रशाम्य अव्ययः तौ सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः द्विवचनं। परस्परम् अकारान्तः पुल्लिङ्गः परस्परशब्दः द्वितीया विभक्तिः एकवचनं। अवदतां वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः द्विवचनम्। उसके बाद अपनी क्षुधा को शांत करके वे दोनों परस्पर बोले, स्वागतम भो मित्र। स्वागतम अकारान्तः नपुंसकलिङ्ग स्वागत शब्दः प्रथमा विभक्तिः एकवचनं। भो अव्ययः मित्र अकारान्तः पुल्लिङ्गः मित्रशब्दः संबोधन प्रथमा विभक्तिः एकवचनं। हे मित्र तुम्हारा स्वागत है।
एतदेकमेव स्थलम् आवयोः क्षुधानिवृत्तेः। एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम्। एकं सर्वनाम नपुंसकलिंग एकशब्दः प्रथमा विभक्तिः एकवचनम्। एव अव्ययः स्थलम् अकारान्तः नपुंसकलिंग स्थलशब्दः प्रथमा विभक्तिः एकवचनम्। आवयोः सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः द्विवचनं। क्षुधानिवृत्तेः इकारान्तः स्त्रीलिङ्गः क्षुधानिवृत्तिशब्दः षष्ठी विभक्तिः एकवचनम्। एतत् एकं विशेषणे स्थलं विशेष्यः। क्षुधायाः निवृत्तिः क्षुधानिवृत्तिः तस्य क्षुधानिवृत्तेः। हम दोनों के भूख मिटाने का यह एक ही स्थान है। तेन स्वभावत एव सुहृद भावो विद्यते खलु आवयोः। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं। स्वभावतः अव्ययः एव अव्ययः। सुहृद भावः अकारान्तः पुल्लिङ्गः सुहृद भावशब्दः प्रथमा विभक्तिः एकवचनं। विद्यते विदसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनं। खलु अव्ययः आवयोः। सर्वनाम अस्मत् शब्दः सप्तमी विभक्तिः द्विवचनम्। उससे हम दोनों में स्वभाव से ही मित्रता है। इत्यन्योन्यम् अभिनन्दन्तौ तौ मूलमायातौ निकटवर्तिनो वृक्षस्य। इति अव्ययः अन्योन्यम् अकारान्तः पुल्लिङ्गः अन्योन्यशब्दः द्वितीया विभक्तिः एकवचनम्। अभिनन्दन्तौ तकारान्तः पुल्लिङ्गः अभिनन्दत् शब्दः प्रथमा विभक्तिः द्विवचनं। तौ सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः द्विवचनं। मूलम् अकारान्तः नपुंसकलिङ्ग मूलशब्दः द्वितीया विभक्तिः एकवचनम्। आयातौ अकारान्तः पुल्लिङ्गः आयातशब्दः प्रथमा विभक्तिः द्विवचनं। निकटवर्तिनः नकारान्तः पुल्लिङ्गः निकटवर्तिन् शब्दः षष्ठी विभक्तिः एकवचनं। वृक्षस्य अकारान्तः पुल्लिङ्गः वृक्षशब्दः षष्ठी विभक्तिः एकवचनं। निकटवर्तिनः विशेषणं वृक्षस्य विशेष्यः। ऐसा वे दोनों एक दूसरे की प्रशंसा करते हुए पास में स्थित वृक्ष के नीचे आए। तत्र विविधान विषयान उद्दिश्य मुहूर्तम तौ गोष्ठी सुखमन्वभवताम्। तत्र अव्ययः विविधान अकारान्तः पुल्लिङ्गः विविधशब्दः द्वितीया विभक्तिः बहुवचनं। विषयान् अकारान्तः पुल्लिङ्गः विषयशब्दः द्वितीया विभक्तिः बहुवचनम्। उद्दिश्य अव्ययः मुहूर्तम् अकारान्तः पुल्लिङ्गः मुहूर्तशब्दः द्वितीया विभक्तिः एकवचनं। तौ सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः द्विवचनं। गोष्ठी सुखम् अकारान्तः नपुंसकलिङ्ग गोष्ठी सुखशब्दः द्वितीया विभक्तिः एकवचनम्। अन्वभवताम् अनुपूर्वक भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः द्विवचनं। विविधान् विशेषणं विषयान् विशेष्यः। गोष्ठ्याः सुखम गोष्ठी सुखम तत् गोष्ठी सुखम। वहाँ वे दोनों अनेक प्रकार के विषयों को उद्देशित करके कुछ समय गोष्ठी सुख का आनंद लिए। कथा प्रसंगेन जम्बूको भाषत। कथा प्रसंगेन अकारान्तः पुल्लिङ्गः कथा प्रसंग शब्दः तृतीया विभक्तिः एकवचनं। जम्बूकः अकारान्तः पुल्लिङ्गः जम्बूकशब्दः प्रथमा विभक्तिः एकवचनम्। अभाषत भाषा व्यक्तायां वाची धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। कथा प्रसंग से सीआर बोला, यदि किंचित व्यसनमत्रोपतिष्ठेत् तर्हि किं करिष्यसि सखे बिडाल। यदि अव्ययः किंचित अव्ययः व्यसनम् अकारान्तः नपुंसकलिङ्ग व्यसनशब्दः प्रथमा विभक्तिः एकवचनम्। अत्र अव्ययः उपतिष्ठेत् उपपूर्वक स्थागतिनिवृत्तो धातुः विधिलिङ्लकार प्रथमपुरुषः एकवचनं। तर्हि अव्ययः किम् अव्ययः करिष्यसि डुक्रियकरणे धातुः लृट्लकार मध्यमपुरुषः एकवचनं। सखे इकारान्तः पुल्लिङ्गः सखी शब्दः संबोधन प्रथमा विभक्तिः एकवचनं। बिडाल अकारान्तः पुल्लिङ्गः बिडालशब्दः संबोधन प्रथमा विभक्तिः एकवचनं। किंचित् विशेषणं व्यसनं विशेष्यः। सखे विशेषणं बिडाल विशेष्यः। हे मित्र बिडाल, यदि यहाँ कोई संकट आए तो क्या करोगे। कथम आत्मानं रक्षिष्यसि कथम अव्ययः आत्मानं नकारान्तः पुल्लिङ्गः आत्मन शब्दः द्वितीया विभक्तिः एकवचनं। रक्षिष्यसि रक्षपालने धातुः लृट्लकार मध्यमपुरुषः एकवचनं। कैसे अपनी रक्षा करोगे। अहम तावत् जानामि सहस्रं रक्षोपायान्। अहम
सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं तावत् अव्ययः। जानामि ज्ञा अवबोधने धातुः लट् लकारम् उत्तमपुरुषः एकवचनं सहस्रम् अकारान्तः नपुंसकलिङ्गः सहस्रशब्दः द्वितीया विभक्तिः एकवचनं रक्षोपायान् अकारान्तः पुल्लिङ्गः रक्षोपायशब्दः द्वितीया विभक्तिः बहुवचनं। मैं हजारों रक्षा के उपायों को जानता हूँ। परम त्वदर्थे चिंता परम मे मन इति। परम अव्ययः त्वदर्थे अव्ययः चिंतापरम अकारान्तः नपुंसकलिङ्गः चिंतापर शब्दः प्रथमा विभक्तिः एकवचनं मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं मनः सकारान्तः नपुंसकलिङ्गः मनस् शब्दः प्रथमा विभक्तिः एकवचनं इति अव्ययः। चिंतापरम विशेषणं मनः विशेष्यः। पर तेरे लिए मेरा मन चिंतित है। मार्जारो कथयत् मार्जारः अकारान्तः पुल्लिङ्गः मार्जार शब्दः प्रथमा विभक्तिः एकवचनं अकथयत् कथवाक्यप्रबन्धे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। बिल्ली ने कहा सखे श्रृगाल सम्यक् जानामि युक्तिमेकां। सखे इकारान्तः पुल्लिङ्गः सखी शब्दः संबोधन प्रथमा विभक्तिः एकवचनं। श्रृगाल अकारान्तः पुल्लिङ्गः श्रृगाल शब्दः संबोधन प्रथमा विभक्तिः एकवचनं। सम्यक् अव्ययः ज्ञानामि ज्ञा अवबोधने धातुः लट् लकार उत्तमपुरुषः एकवचनं। युक्तिम् इकारान्तः स्त्रीलिङ्गः युक्तिशब्दः द्वितीया विभक्तिः एकवचनं। एकां सर्वनाम स्त्रीलिङ्ग एकशब्दः द्वितीया विभक्तिः एकवचनं। सखे विशेषणं श्रृगाल विशेष्यः। एकां विशेषणं युक्तिं विशेष्यः। हे मित्र श्रृगाल मैं एक युक्ति को अच्छे प्रकार से जानता हूँ। सा विफला चेत प्राप्स्यामि दुर्गतिम इति। सा सर्वनाम स्त्रीलिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं विफला आकारान्तः स्त्रीलिंगः विफला शब्दः प्रथमा विभक्तिः एकवचनं। चेत अव्ययः प्राप्स्यामि प्रपूर्वक आप्लुरिगतो धातुः लट् लकार उत्तमपुरुषः एकवचनं। दुर्गतिम इकारान्तः स्त्रीलिंगः दुर्गति शब्दः द्वितीया विभक्तिः एकवचनम् इति अव्ययः। सा विशेषणं विफला विशेष्यः। वह विफल हुई तो मैं दुर्गति को प्राप्त होऊंगा। तदाकर्ण्य स गोमायुः सख्यै इदमाह। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं। आकर्ण्य अव्ययः। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। गोमायुः उकारान्तः पुल्लिङ्गः गोमायु शब्दः प्रथमा विभक्ति एकवचनं। सख्यै इकारान्तः पुल्लिङ्गः सखी शब्दः चतुर्थी विभक्तिः एकवचनम्। इदं सर्वनाम नपुंसकलिङ्ग इदं शब्दः द्वितीया विभक्तिः एकवचनम्। आह ब्रूय व्यक्तायां वाचि धातुः लट् लकार प्रथमपुरुषः एकवचनं। सह विशेषणं गोमायुः विशेष्यः। उसको सुनकर वह श्रृगाल मित्र से यह कहा अहह बलवती मे चिंता मंदभाग्यस्य तव कृते। अहह अव्ययः बलवती ईकारान्तः स्त्रीलिङ्गः बलवती शब्दः प्रथमा विभक्तिः एकवचनं। मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं। चिंता आकारान्तः स्त्रीलिङ्गः चिंता शब्दः प्रथमा विभक्तिः एकवचनं। मंदभाग्यस्य अकारान्तः पुल्लिङ्गः मंदभाग्य शब्दः षष्ठी विभक्तिः एकवचनं। तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं। कृते अव्ययः। बलवती विशेषणं चिंता विशेष्यः। मंदं भाग्यं यस्य सः मंदभाग्यः तस्य मंदभाग्यस्य। मंदभाग्य वाले तेरे लिए मुझे बड़ी चिंता है। शिक्षयामि त्वाम् अन्याः काश्चन युक्तिः। शिक्षयामि शिक्ष विद्योपादाने धातुः लट् लकार उत्तमपुरुषः एकवचनं। त्वां सर्वनाम युष्मत् शब्दः द्वितीया विभक्तिः एकवचनं। अन्याः सर्वनाम स्त्रीलिंग अन्यत् शब्दः द्वितीया विभक्तिः बहुवचनं। काश्चन अव्ययः। युक्तिः इकारान्तः स्त्रीलिङ्गः युक्तिशब्दः द्वितीया विभक्तिः बहुवचनं। अन्याः काश्चन विशेषणे युक्तिः विशेष्यः। मैं तुझे
कुछ अन्य युक्तियाँ सिखाता हूँ। इति यावत् सो अवदत् तावत् तत्र प्राप्ताः केऽपि सारमेयाः व्याधाश्च। इति अव्ययः यावत् अव्ययः सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनम् अवदत् वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं तावत् अव्ययः तत्र अव्ययः प्राप्ताः अकारान्तः पुल्लिङ्गः प्राप्तशब्दः प्रथमा विभक्तिः बहुवचनं के सर्वनामपुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः बहुवचनम् अपि अव्ययः सारमेयाः अकारान्तः पुल्लिङ्गः सारमेयशब्दः प्रथमा विभक्तिः बहुवचनं व्याधाः अकारान्तः पुल्लिङ्गः व्याधशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः। के विशेषणं सारमेयाः विशेष्यः व्याधाः विशेष्यः। उसने जितने में ऐसा कहा उतने में वहाँ कुछ कुत्ते और शिकारी आए। तान दृष्ट्वा सत्वरं वृक्षशिखरम् आरोहत् स बिडालः। तान सर्वनामपुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः बहुवचनं दृष्ट्वा अव्ययः सत्वरम् अकारान्तः नपुंसकलिङ्ग सत्वरशब्दः प्रथमा विभक्तिः एकवचनं वृक्षशिखरम् अकारान्तः पुल्लिङ्गः वृक्षशिखरशब्दः द्वितीया विभक्तिः एकवचनम् आरोहत् रुहबीजजन्मनि प्रादुर्भावे च धातुः लङ्लकार प्रथमपुरुषः एकवचनं सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं बिडालः अकारान्तः पुल्लिङ्गः बिडालशब्दः प्रथमा विभक्तिः एकवचनं सः विशेषणं बिडालः विशेष्यः। वृक्षस्य शिखरः वृक्षशिखरः तं वृक्षशिखरम्। उनको देखकर वह बिल्ला शीघ्र वृक्ष के चोटी पर पहुंच गया। सवंचकस्तु बुद्धिचातुर्यं प्रदर्शयितुं का युक्तिरधुना विधेया इति विचारयन् यावत् चलचित्तस्तिष्ठति तावद् आक्रान्तः स तैः सारमेयैर्व्यापादितश्च। सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं वंचकः अकारान्तः पुल्लिङ्गः वंचकशब्दः प्रथमा विभक्तिः एकवचनं तु अव्ययः बुद्धिचातुर्यम् अकारान्तः नपुंसकलिङ्ग बुद्धिचातुर्यशब्दः द्वितीया विभक्तिः एकवचनं प्रदर्शयितुम् अव्ययः का सर्वनाम स्त्रीलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनं युक्तिः इकारान्तः स्त्रीलिङ्गः युक्तिशब्दः प्रथमा विभक्तिः एकवचनम् अधुना अव्ययः विधेया आकारान्तः स्त्रीलिङ्गः विधेया शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः विचारयन् तकारान्तः पुल्लिङ्गः विचारयत् शब्दः प्रथमा विभक्तिः एकवचनं यावत् अव्ययः चलचित्तः अकारान्तः पुल्लिङ्गः चलचित्तशब्दः प्रथमा विभक्तिः एकवचनं तिष्ठति स्थागतिनिवृत्तौ धातुः लट्लकार प्रथमपुरुषः एकवचनं तावत् अव्ययः आक्रान्तः अकारान्तः पुल्लिङ्गः आक्रान्तशब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं तैः सर्वनामपुल्लिङ्ग तत्शब्दः तृतीया विभक्तिः बहुवचनं सारमेयैः अकारान्तः पुल्लिङ्गः सारमेयशब्दः तृतीया विभक्तिः बहुवचनं व्यापादितः अकारान्तः पुल्लिङ्गः व्यापादितशब्दः प्रथमा विभक्तिः एकवचनं सः विशेषणं वंचकः विशेष्यः तैः विशेषणं सारमेयैः विशेष्यः का विशेषणं युक्तिः विशेष्यः बुद्धेः चातुर्यं बुद्धिचातुर्यं तत् बुद्धिचातुर्यं। वह ठगी तो बुद्धि की चतुरता को दिखाने के लिए अब कौन सी युक्ति प्रयोग करनी चाहिए ऐसा विचार करता हुआ जैसे ही बुद्धि को दौड़ाता है वैसे ही वह उन कुत्तों के द्वारा आक्रमित होता है और मारा जाता है। इति नवदशः पाठः।